आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः आयुः सत्तबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः